श्रुतिस्मृति पुराणानां आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरं अपार करुणा सिंधुं ज्ञानदं शांत रूपिणं श्रीचंद्रशेखर गुरुं प्रणमामि मुदान्वहम्। इमान्तेधिगं प्रभारे महामहिमस्य स्तोत्रे धिषणागत्ता आनजे तमुत्सवे च प्रसवे चासा सहिमिन्द्रन् देवासश्चमासामदन्ननो अस्य श्रवो नद्यः सप्त बिभ्रतिद्या वाक्षामा पृथिवीतरिषतम् वपुः अस्मे सूर्या चन्द्रमसाभिचक्षे श्रद्धेकमिन्द्रशरतो वितर्तुरम् संस्मार्थम् मघवन् प्रावासातगे जैत्रङ्गन्ते अनुमदामसङ्गमे आजाना इन्द्रमनासा पुरुष्टुतत्वागध्यो मघवन् शर्मागच्छनः वयञ्जाये भत्वजा युजावृता भत्माकमम् शमुदा वा भरे भरे अस्मद्भ्यामिन्द्रवरेव सुगम् क्रेधि प्रशत्रूणाम् मघवन्दृष्ट्याज नानाहित्वा हवामाना जना इमे धनानाम् धर्तरवासा विपन्यवाः अस्माकम् स्मारथमातिष्ठ सातगे धैत्रम् हीन्द्रनिभेतम् मनस्तव ॐ शान्तिश्शान्तिश्शान्तिः हरिः ॐ।